सर्वे स्वस्वस्थानेषु उपविशन्तु। भवानी शंकरो वंदे। विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयः प्राप्तिनिमित्ताय नमः सोमार्धधारिणे। उज्जैनस्थ महर्षि सांदीपनी राष्ट्रीय वेद प्रतिष्ठानम्, वेरावलस्थ श्री सोमनाथ संस्कृत विश्वविद्यालय एवं च संत श्री संध्यागिरी बापू संस्कृत वेद विद्यालय सामख्याली इत्येषां संयुक्त तत्वाधाने आयोजितायां त्रिदिवसीय अखिल भारतीय वैदिक संगोष्ठ्यां अयं जानकी शरणः आचार्यः भवतां समेषां स्वागतं करोति। मान्याः, वेदाः भारतीय जनमानसार्थं धर्मदर्शन रूपयोः प्राणस्वरूपः विद्यन्ते। भारतीयानां या प्राणशक्तिः दृग्गोचरी भवति सा मूलरूपेण वेदस्यैव कार्यरूपा अस्ति। अतः भारतीयसंस्कृतेः मूलरूपान् वेदान् आश्रित्य कर्मकाण्डसंस्कारविज्ञानमिति विषयमादाय अत्र दिवसत्रयव्यापिनी इयं वैदिकसङ्गोष्ठी अत्र आयोजिता वर्तते। तत्र उद्घाटनसत्रे अस्मिन् कार्यक्रमस्य उद्घाटनं भारतीयपरम्परानुसारेण वैदिकमङ्गलाचरणे भवति। तदर्थम् अहं सन्त श्री सन्ध्यागिरिबापू संस्कृतवेदविद्यालयस्य ये माणवकाः छात्राः सन्ति तान् अहं सम्प्रार्थये, ते अत्र आगत्य वैदिकं मङ्गलाचरणं कृत्वा अस्य कार्यक्रमस्य वैदिकमङ्गलाचरणेन ते उद्घाटनं अत्र वैदिकं मङ्गलाचरणं ते विदधतु। प्रायाभ्यो भायान्नाः पाशुभ्याः विश्वानि देवा सवे तद्दुरेता नेपरासो वा जद्भद्रान्तन्न आसु वा। ॐ शान्ति शान्ति शान्ति। इत्थंरूपेण वैदिकमङ्गलाचरणम् अत्र गीतवद्भ्यः समेभ्यः माणवकेभ्यः साधुवादः। सम्प्रति अहं राज्यपालमुख्यान् मञ्चस्थमहानुभावान् सम्प्रार्थये यत् ते दीपप्रागट्यद्वारा अस्याः वैदिकसङ्गोष्ठ्याः उद्घाटनं कुर्वन्तु इति। हरिः ॐ। अग्निर्ज्योतिर्ज्योतिरगनेः स्वाहा सूर्योज्योतिर्ज्योतिः सूर्यः स्वाहा। अग्निर्वर्चोज्योतिर्वर्चः स्वाहा सूर्योवर्चोज्योतिर्वर्चः स्वाहा। ज्योतिः सूर्यः सूर्योज्योतिः स्वाहा। दीपज्योतिः परब्रह्म दीपज्योतिर्जनार्दनः
दीपो हरतु मे पापं दीपदेव नमोस्तु ते। दीपः ज्ञानस्वरूपः भवति, अतः दीपप्रज्वालनेन अस्याः वैदिकसङ्गोष्ठ्याः उद्घाटनम् अत्र जातम्, अतः ज्ञानरूपा इयं वैदिकसङ्गोष्ठी भविष्यति। सम्प्रति अहम् अत्र सन्तश्रीसन्ध्यागिरिबापु संस्कृतवेदविद्यालयस्य ये छात्राः सन्ति ते अत्र समागत्य अत्र ये मञ्चस्थमहानुभावाः सन्ति, अस्माकं गुजरातराज्यस्य माननीयाः राज्यपालमहोदयाः सन्ति, अन्ये ये मञ्चस्थमहानुभावाः सन्ति, भारतस्य नानाभ्यः स्थानेभ्यः ये समागताः ये वैदिकाः विद्वांसः सन्ति, ये च भक्ताः सन्ति, तेषां समेषामपि अत्र स्वागतगीतद्वारा अत्रत्य ये सन्तश्रीसन्ध्यागिरिबापू संस्कृतवेदविद्यालयस्य छात्राः सन्ति ते संस्कृतगीतद्वारा सर्वान् स्वागतीकरिष्यन्ति। सङ्गीतस्य मूलं तु वेदः एव वर्तते, अतः तत्रापि सामवेदः विशिष्य, अतः इमे वैदिकाः छात्राः अपि अत्र आगत्य सङ्गीतेन अत्र उपस्थितान् सर्वान् स्वागतीकृतवन्तः, अतः एतेभ्यः समेभ्यः गीतवद्भ्यः अत्र धन्यवादम् अहं विज्ञापयामि। सम्प्रति अहं मञ्चस्थ विराजमानमाननीयराज्यपालश्री अनन्तरम् इतरे ये अध्यापकाः इतरे ये अस्माकं महानुभावाः वर्तन्ते अत्र उपस्थिताः ये सर्वेपि महानुभावाः वर्तन्ते तेषां शाब्दिकं स्वागतं कर्तुम् अहं पूज्यगिरि पूज्य भगवद्गिरि बापू महोदयान् अहं सम्प्रार्थये।
पूज्य भगवद्गिरी बापू महाभागः अत्र गिरनारी एजुकेशन एंड चैरिटेबल ट्रस्ट इत्यस्य अध्यक्षः वर्तन्ते अपि च संत श्री संध्यागिरी बापू संस्कृत वेद विद्यालयस्य संस्थापकः अपि वर्तन्ते तान् अहम् अनुरुन्धे अत्र ते मञ्च उपरि आगत्य सर्वेषां शाब्दिकं स्वागतं कुर्वन्तु इति पूज्य संत श्री संध्यागिरी बापू महोदयान् मम सद्गुरुन् प्रणम्य महामहिम शालीन गुजरात राज्य से राज्यपाल सत्रास्य से उद्घाटक अध्यक्ष श्रीमंत प्रोफेसर ओ पी कोहली महोदय श्री सोमनाथ संस्कृत यूनिवर्सिटी विश्वविद्यालय से कुलपते प्रोफेसर श्री अर्कनाथ चौधरी महाशय महर्षि शांतिपनि राष्ट्रीय वेद विद्या प्रतिष्ठान उज्जैनत समागता उपाध्यक्ष मुख्यवक्तार प्रोफेसर रवींद्र मुले महाभाग परम वंदनीय श्री भास्कर मुनि महोदय सरस्वती समुपासक वेद विद्याधित गुरुव समागता अतिथेय दानवीर भक्ता सेवका श्री कच्छ कर्मकांडविद विप्रा श्री बनासकाठ कर्मकांडविद विप्रा संस्कृतानुरागिण गिरनारी परिवार से अद्य अस्मिन् संध्यागिरी संस्कृत वेद विद्यालय परिसरे आश्रम परिसर श्रेय भवताम सर्वेषां दर्शनं कृत्वा ममोद्यतमे मन अस्मिन् वैदिक संगोष्ठायां भवताम सर्वेषां सर्वासां भूरि भूरि स्वागतं विहारामि अस्मिन् वैदिक महासम्मेलन यज्ञे प्रदत्त आहुतिभिः विश्वकल्याणं राष्ट्रकल्याणं अपि च जनजनकल्याणं भवेत् इति शङ्का अवकाशः नास्ति तदर्थम् श्री गिरनारी एजुकेशन एवं चैरिटेबल ट्रस्ट संचालित संत श्री संध्यागिरी बापू संस्कृत वेद विद्यालय संत श्री संध्यागिरी बापू गुरुनाम आशीर्वादेन संत श्री देवगिरी बापू नाम कृपया प्रारंभ दिनांक 1/7/2003 तमे वर्ष उटज मध्ये पंच ऋषि कुमार अभवत कालक्रमेण एषा संस्था उत्तरोत्तर विश्व विकासोन्मुखी भूत्वा वटवृक्ष समाजाता अस्माकं संस्था ऋषिकुमाराणां कृते आवास निवास भोजनादिकं निःशुल्कं प्रदत्त्वा वेद वेदांग पुराणशास्त्रादिकं पाठयति अत्र अधुना शत ऋषि कुमाराणां निवसन्ति एवं च अस्माकं प्राणभूतानां षट्शतं धेनूनां सम्यक् प्राकारेण प्रकारेण पालनं विवस्वत्मण्डले क्रियते अस्मिन् प्रसङ्गे बेक टू वेदास इति स्मारं स्मारं आनन्देन मग्नो भुक्त्वा वेदामृतजलं पीत्वा विद्वज्जनरूपगङ्गायां स्नानत्वा पूजायानां संध्यागिरिबापू शरणानां स्वप्नं दर्शयामि अन्ते च अद्य क्रिया कामदुधा कर्तूनां सत्याशिष सम्पत्ति भूमिदेवः आसन श्रुतय रश्मि जगत सुजात त्यागगरित बहुमान पात्रम् अद्य भवतां सर्वेषाम् आगमनेन इयं धरा साक्षात् वेदपुरुषैः पाविता वयं च पवित्रीकृता अथ वयं कीर्तिकीर्त्या धन्या इति उक्त्वा विरामे वन्दे मातरम् अभ्यागतानां स्वागतम् अस्माकिनी संस्कृतिः वर्तते न केवलं शाब्दिकं स्वागतम् अत्र विधास्यते अपि तु अभ्यागतानाम् अत्र पुष्पगुच्छेन स्मृतिचिह्नप्रदानेन राङ्कवप्रदानेन अपि स्वागतं भविष्यति अतः अस्मिन् कार्यक्रमे उद्घाटनसत्रे अध्यक्षरूपेण विराजमानः अत्र गुजरातराज्यस्य माननीयः राज्यपालमहोदयः श्री ओ पी कोह्लीजी महाभागः तेषां पुष्पगुच्छप्रदानेन स्वागतं करिष्यन्ति पूज्य भगवद्गिरिबापुमहोदयः तेन सममेव राङ्कवेनपि स्वागतं करिष्यन्ति प्रोफेसर् अर्कनाथ चौधरी महोदयः कुलपतिः श्री सोमनाथ संस्कृतविश्वविद्यालयस्य वयं सर्वेपि करतलध्वनिना अपि अत्र अस्माकम् अभ्यागतानां स्वागतं कुर्मः एवमेव पूज्य भगवद्गिरिबापुमहोदयः स्मृतिचिह्नप्रदानेन माननीयराज्यपालमहोदयानां स्वागतं करिष्यन्ति अत्रैव मञ्चे विराजमानाः वर्तन्ते प्रोफेसर् अर्कनाथचौधरी महोदयः ते श्रीसोमनाथसंस्कृतविश्वविद्यालयस्य कुलपतयः वर्तन्ते तेषां पुष्पगुच्छप्रदानेन गोविन्दभाई पटेल ट्रस्टी श्री गिरनारी एजुकेशन एंड चैरिटेबल ट्रस्ट तथा राङ्कवप्रदानेन श्री दयाराम महाराज एते अत्र आगत्य स्वागतं करिष्यन्ति प्रोफेसर् अर्कनाथचौधरी महाभागानां वयमपि सर्वे करतलध्वनिना तेषां स्वागते अत्र वयमपि सम्मिलिताः भवाम एवमेव अत्र प्रोफेसर् रवीन्द्रमूलेमहामहोदयः अपि अत्र विराजमानः वर्तन्ते तेषां पुष्पगुच्छप्रदानेन तथा राङ्कवप्रदानेन च स्वागतं करिष्यन्ति श्री अतुल अग्रवाल तथा श्री रमेशभाई दादल् महोदयः
प्रोफेसर रविंद्र मूले महोदयः राष्ट्र महर्षि सांदीपनी राष्ट्रीय संस्कृत वेद प्रतिष्ठानस्य उपाध्यक्षः वर्तन्ते, अतः तेषां स्वागतम् इदानीं विधीयते। एवमेव अत्र उपस्थितः पूज्य भास्कर मुनि महोदयः अपि अत्र अस्माकं मध्ये विराजमानः वर्तन्ते, तेषामपि पुष्पगुच्छ प्रदानेन स्वागतं करिष्यति। रापर धारा सभ्य श्री पंकज भाई मेहता तथा रांकवेन स्वागतं विधास्यति अविनाश भाई जोशी महोदयः। एवमेव अत्र मञ्चे विराजमानः वर्तन्ते पूज्य भगवद्गिरि बापू महोदयः, तेषामपि पुष्पगुच्छ प्रदानेन स्वागतं करिष्यति श्री मूलजी भाई म्यात्रा तथा रांकवेन स्वागतं विधास्यति श्री गिरिजाशंकर जोशी बाबू महाराज महोदयः। इत्थं